श्रीगुरुभ्यो नमः। उपास्ययोः ऐक्यं यदि प्रत्यभिज्ञायते तर्हि उपासन ऐक्यम् इति उत्सर्गतः निर्णयः कृतः। तदर्थं पञ्चाग्निविद्या उदाहृता। पञ्चाग्निविद्या छान्दोग्येऽपि पठ्यते, बृहदारण्यकेऽपि पठ्यते। इदमेकमेव उपासनं वा भिन्नं वा इति विचारः प्रस्तुतः। पूर्वपक्षिणा उक्तम् एकमिति वक्तुं न शक्यते, यतः छान्दोग्ये पञ्च अग्नयः उक्ताः, बृहदारण्यके तु षष्ठः अन्यः अग्निः उच्यते। तस्मात् इदम् एकम् उपासनम् इति वक्तुं न शक्यते इति पूर्वपक्षः कृतः। तत्र समाधानार्थम् अयं ग्रन्थः आगतः। नैष दोषः, यतः एकस्यामपि विद्यायाम् एवं जातीयको गुणभेदः उपपद्यते। स्वल्पः गुणभेदस्तु उपपद्यते। यद्यपि षष्ठस्य अग्नेः उपसंहारो भविष्यति, उपसंहारो न सम्भवति, तथापि द्विप्रभृतीनां पञ्चानाम् अग्नीनाम् उभयत्र प्रत्यभिज्ञायमानत्वान् न विद्याभेदो भवितुमर्हति। पञ्च अग्नयस्तु उभयत्र प्रत्यभिज्ञायन्ते, अत एव विद्याभेदो नास्ति। न हि षोडशिग्रहण अग्रहणयोः अतिरात्रो भिद्यते इति, अतिरात्रो न भिद्यते, विकल्पेन अनुष्ठानं तद्वदेव अत्रापि भवतु इति एकः पक्षः। अपरस्तु पक्षः, पठ्यतेऽपि च षष्ठः अग्निः छन्दोगैः तं प्रेतं दिष्टम् इतोऽग्नय एव हरन्ति इति। तर्हि किं जातम्? उभयत्रापि षडग्नयः सन्ति, पठ्यते खलु षष्ठः अग्निः छन्दोगैरपि पठ्यते, तर्हि तदपि योज्यताम्। तर्हि उभयत्रापि षडग्नयः लब्धाः इति कृत्वा अपि विरोधः परिहर्तुं शक्यते, विकल्पोऽपि मास्तु इति। अनन्तरं पुनः तृतीयपक्षस्तु उच्यते, वाजसेनेयिनस्तु साम्पादिकेषु पञ्चसु अग्निषु अनुवृत्तायाः समिद्धूमादिकल्पनायाः निवृत्तये तस्य अग्निरेव अग्निर्भवति समित् समित् इत्यादि समामनन्ति स नित्यानुवादः इति वा अस्तु। इदं भाष्यं पठित्वा इदं पक्षान्तरम् इति न प्रतीयेत, परन्तु पक्षान्तरमेव तत्, यतः अग्रिमपङ्क्तिं दृष्ट्वा निर्णयो भवति। अत्र किमुक्तम् इत्युक्ते, विकल्पं वारयितुं किं कर्तव्यमिति आसीत्? उभयत्रापि षडेव अग्नयः उपास्याः भवन्तु इति। आम्, एवं स्वीकर्तुं शक्यते। वस्तुतस्तु तथा न, पञ्चानामेव अग्नीनाम् उपास्यत्वम्। यदुक्तं भवता बृहदारण्यके षष्ठः कश्चन अग्निः श्रुतः इति, परन्तु सः उपास्यत्वेन न श्रुतः, श्रुतः तावदेव। कथं तर्हि तद्वाक्यं व्यर्थं स्यात्? यदि तस्य उपास्यत्वं न विवक्षितं षष्ठस्य अग्नेः बृहदारण्यके, तर्हि तद् बृहदारण्यकवाक्यं व्यर्थं स्याद् वा न वा इति पृष्टे उच्यते। वाजसनेयिनस्तु साम्पादिकेषु पञ्चसु अग्निषु अनुवृत्तायाः समिद्धूमादिकल्पनायाः निवृत्तये तस्य अग्निरेव अग्निर्भवति समित् समित् इत्यादि समामनन्ति स नित्यानुवादः इत्युक्ते उपासनार्थं न। किं तर्हि इत्युक्ते काल्पनिक अग्नीनां निवृत्त्यर्थम् इति। अस्य कोऽर्थः इत्युक्ते, अथैनम् अग्नये हरन्ति इति इदं वाक्यम् आरभ्यते। अथैनम् अग्नये हरन्ति तस्य अग्निरेव अग्निर्भवति समित् समित् इत्यादि वाक्यम्। अथ एनम्, अथ इत्युक्ते यः उपासकः पञ्चाग्निविद्यानुष्ठाता यः वर्तते, तस्य मरणे जाते तम् अग्नये हरन्ति, तस्य दाहाय तं नयन्ति, अग्नौ दाहं कर्तुं तदीयं शरीरं नयन्ति। तत्र किम् अग्निः कः इत्युक्ते, यः प्रसिद्धः अग्निः स एव अग्निः, या प्रसिद्धा समित् सा एव समित् इति, न तु काल्पनिकं न। उपासनार्थं काल्पनिकाः एते पदार्थाः उक्ताः। इदानीं तु तत्र काल्पनिकत्वं वारयितुम्, अत्र तु वस्तुगत्या यः अग्निः स एव अग्निः, वस्तुगत्या या समित् सा एव समित् इत्येवं काल्पनिकानां पदार्थानां तत्र निवृत्त्यर्थं तद्वचनं, निवृत्त्यर्थं।
अन्यथा तत्रापि काल्पनिकमेव किमपि इति चिन्त्येत अस्य उपासकस्य ऊर्ध्वक्रिया एवं कर्तव्या इति कस्यचित् भ्रमो भवेत्। तथा मा भूत् इत्येतदर्थं वस्तुगत्या और्ध्वदेहिककर्मणि यः अग्निः स एव अग्निः, या समित् सा एव समित् इत्येतद् बोधयितुं तद्वाक्यं प्रवृत्तम्। एवञ्च तत्र षष्ठस्य अग्नेः पठनम् उपासनार्थं न। तस्मात् इदानीं क्लेशः एव नास्ति, एकमेव उपासनं छान्दोग्ये बृहदारण्यके च इति निर्णयितुं कोऽपि श्रमो नास्ति इति। अथापि उपासनार्थ एष वादः। इदानीं पश्यतु पुनः पक्षान्तरं पूर्वोक्तरीत्या मध्यमपक्षः कश्चन उक्तः तद्वदेव उपासनार्थमेव इदमपि उच्यते इत्युच्यते चेदपि षष्ठस्य अग्नेः बृहदारण्यके पाठः उपासनार्थमेव तस्य उपास्यत्वम् अस्त्येव इति उच्यते चेदपि कृत्वा चिन्तया तथापि स गुणः शक्यते छन्दोगैरपि उपसंहर्तुं। तर्हि छान्दोग्ये तस्य उपसंहारः कर्तव्यः, क्रियतां तावदेव। अवगतं वा? बृहदारण्यके षष्ठस्य अग्नेः पाठः उपासनार्थः इत्येव स्वीक्रियते चेदपि छान्दोग्ये तस्य उपसंहारः कर्तव्यः, उपासनभेदो न वक्तव्यः। न चात्र पञ्चसङ्ख्याविरोधः आशङ्क्यः। इदानीं शङ्का भवति, उपसंहारो न कर्तुं शक्यते इत्युक्तं किल पूर्वपक्षकाले, यतः पञ्च अग्नयः इति विशिष्य वचनं वर्तते। तर्हि न उपलक्षणमिति वक्तुं न शक्यते इति, उपलक्षणमिति न वक्तव्यं, पञ्चत्वसङ्ख्याविरोधो भवति विशिष्य उक्तं किल, उपलक्षणत्वकल्पनमेव अन्याय्यम् इति पूर्वपक्षिणा उक्तम्। न चात्र पञ्चसङ्ख्याविरोधः आशङ्क्यः। तस्य समाधानमुच्यते साम्पादिकाग्न्यभिप्रायाह्येषा पञ्चसङ्ख्या नित्यानुवादभूता न विधिसमवायिनी इति अदोषः इति। तत्र पञ्च इति किमुच्यते, यद्यपि षष्ठस्य अग्नेरपि उपास्यत्वमस्ति, परन्तु उपास्येषु अग्निषु मध्ये पञ्च अग्नयः काल्पनिकाः, एकस्तु वास्तविकः इति अभिप्रायः। साम्पादिक अग्नयः कति वर्तन्ते? पञ्च। साम्पादिकं नाम काल्पनिकं, द्विलोकः पर्जन्यः इत्येते सर्वे वस्तुगत्या अग्नयो न भवन्ति, अग्नित्वं तत्र कल्पितं। तर्हि आरोपित अग्नित्ववन्तः पञ्च, एकस्तु वास्तविकः अग्निः, षण्णाम् उपास्यत्वम् इत्यस्तु इति रीत्या श्रुता पञ्चत्वसङ्ख्या साङ्पादिक अग्निभिप्राया ह्येषा पञ्चत्वसङ्ख्या नित्यानुवादभूता न विधिसमवायिनी इति अदोषः। विधिसम्बद्धा नास्ति इति। तत्र किमस्ति, पञ्चैव इत्यत्र तात्पर्यं नास्ति इति। षष्ठस्य उपास्यत्ववारणे तात्पर्यं नास्ति, उपासनाविधौ पञ्चैव उपास्याः इत्येतत् बोधयितुं पञ्च इति नोक्तं, किन्तु साम्पादिकाः अग्नयः पञ्चैव इति तात्पर्यम्। उपास्यास्तु षड् भवन्तु इति योजयितुं शक्यते। एवमपि दोषो वारयितुं शक्यते, उपासनभेदः वारयितुं शक्यते। एवम् इदं जातम्। एवं प्राणसंवादादिष्वपि अधिकस्य गुणस्य इतरत्र उपसंहारो न विरुध्यते इति। प्राणोपासनम् एकम् उदाहरणं, यो ह वै ज्येष्ठञ्च श्रेष्ठञ्च वेद इत्यादि स्थलम् उदाहरणं। तत्र उपासनाभेदः उक्तः, तत्रापि मास्तु यः कश्चन गुणभेदः कुत्रचित् श्रूयमाणः अन्यत्र योजनीयः, तावदेव। एकत्र श्रुतम् अन्यत्र योजनीयम् इति न, एवं रीत्या विरोधः परिहर्तुं शक्यते। न च आवापोद्वापभेद वेद्यभेदो विद्याभेदश्च आशङ्क्यः इति पूर्वम् उक्तमासीत्। नाम एकत्र एकं स्वीक्रियते, एकत्र एकं न स्वीक्रियते, न पठ्यते न पठ्यते इत्यादि भेदेन विद्याभेदः नैव आशङ्क्यः। कस्यचित् वेद्यांशस्य आवापोद्वापयोरपि भूयसो वेद्यराशेः अभेदावगमात् इत्युक्ते कस्यचित् गुणस्य अपठनेपि भूयसां गुणानां पठनं वर्तते खलु, समानं। भूयसां तत्र प्रत्यभिज्ञार्थं किमपेक्षते? भूयसां कौल्यमपेक्षते, तावदेव। तदेव इदम् इति भवति। स्वल्पस्य वैलक्षण्येपि भूयसाम् अवैलक्षण्यात् तत्र उपासनैक्यं निर्णेतुं शक्यते। तदेव उक्तं, कस्यचित् वेद्यांशस्य आवाप उद्वापयोरपि। कश्चित् वेद्यांशः
कुत्रचित् न पठितः कुत्रचित् पठितः इत्यादिकं स्यात्। तथापि भूयसो वेद्यराशिः अभेदावगमान् भूयांसः अंशाः तत्र उक्ता एव अत्रापि उक्ताः इति अवगम्यते इति कृत्वा उपासना ऐक्यं निर्णेतव्यं। तस्मात् ऐकविद्यमेव इति सिद्धान्तः कृतः। इतः परम् अन्येपि केचन प्रश्नाः पूर्वपक्षिणा उद्भाविताः परिह्रियन्ते। स्वाध्यायस्य तथात्वेन हि समाचारोऽधिकाराच्च सववच्च तन्नियमः इति दीर्घं सूत्रम्। समाचारेऽधिकाराच्च सत्यं स्वाध्यायस्य तथात्वेन हि समाचारेऽधिकाराच्च सववच्च तन्नियमः। यदप्युक्तम् आथर्वणिकानां विद्यां प्रति शिरोव्रताद्यपेक्षणात् अन्येषां च तद् अनपेक्षणात् विद्याभेद इति मन्यते वा? आथर्वणिकानां तत्र शिरोव्रतम् उक्तम्, अन्येषां तन्नोक्तम्। तत् प्रत्युच्यते। स्वाध्यायस्यैव धर्मो न विद्यायाः स्वाध्यायस्यैष धर्मः। एषः शिरोव्रतम् इति यदि उक्तं तद् उपासनायाः अङ्गमेव न, किन्तु स्वाध्यायस्य अङ्गम्। स्वाध्यायो नाम कः? उपासनाविधिवाक्यानाम् अध्ययनम्। उपासनाविधायकानां वाक्यानां गुरुमुखात् यद् अध्ययनं तस्य अध्ययनस्य काले शिरोव्रतं कर्तव्यम् इत्यर्थः। इदानीं किं भवति इत्युक्ते अध्ययनस्य अङ्गं वाक्यस्य पठनं, वाक्यस्य गुरुमुखात् अध्ययनं यदस्ति तस्य अङ्गं शिरोव्रतं, न तु उपासनस्य विहितस्य उपासनस्य अङ्गं न इति। कथमिदम् अवगम्यते? यतः तथात्वेन स्वाध्यायधर्मत्वेन समाचारे वेदव्रतोपदेशपरे ग्रन्थे आथर्वणिकाः इदमपि वेदव्रतत्वेन त्वेन व्याख्यातम् इति समामनन्ति इति। पश्यन्तु सूत्रे स्वाध्यायस्य तथात्वेन हि समाचारे अधिकाराच्च। समाचारः इति कश्चन ग्रन्थः अध्ययन स्वाध्यायधर्मान् विधत्ते। तेषां स्वाध्यायसम्बन्धिनः ये धर्माः तान् विधत्ते कश्चित् ग्रन्थः, तस्य नाम समाचारः इति। स्वाध्यायधर्मत्वेन समाचारे वेदव्रतोपदेशपरे ग्रन्थे। वेदव्रतं तत्र समावर्तनात् पूर्वम् अनेके व्रतविशेषाः, तत्र वेदव्रतम् इति व्रतं, तस्य वेदव्रतस्य उपदेश तत्र उपदेशसन्दर्भे ग्रन्थे आथर्वणिकाः इदमपि वेदव्रतत्वेन व्याख्यातम् इति समामनन्ति। इदमपि वेदव्रतम् इति। वेदव्रतम् इति कोऽर्थः? वेदस्य अध्ययनकाले पालनीयाः आचारविशेषाः। नैतदचीर्णव्रतः अधीते इति च अधिकृतविषयात् एतच्छब्दात् अध्ययनशब्दाच्च स्वोपनिषदध्ययनधर्मः एव एषः इति निर्धार्यते। स्वशाखीया या उपनिषत् तस्याः उपनिषदः अध्ययनम् इति व्रतमध्ये वर्तते। समावर्तनात् पूर्वम् उपनिषद्व्रतं, तस्य उपनिषद्व्रतस्य नाम तदध्ययनस्य काले एतादृशम् इदं कर्तव्यं। शिरोव्रतम् इत्यपि अधिकमेकम् अङ्गं कर्तव्यम् इत्येव तात्पर्यं, न तु तस्य तत्र उपासनकाले इदं कर्तव्यम् इति अर्थो नास्ति, अभिप्रायो नास्ति इति स्पष्टम्। अङ्गं न एतत् अचीर्णव्रतः अधीते इति वाक्यं मुण्डकोपनिषदि। अत्रापि अधिकृतविषयात् एतच्छब्दात् एतत् इति अधिकृतविषयः अध्ययनम् इदानीं प्रकृतं तद्विषयकः एतच्छब्दः वर्तते, अध्ययनशब्दश्च वर्तते इति कृत्वा अध्ययनस्यैव इदमङ्गं न तु उपासनस्य इति निर्धार्यते। ननु च तेषामेव इतां ब्रह्मविद्यां वदेत शिरोव्रतं विधिवत् यैस्तु चीर्णम् इति ब्रह्मविद्यासंयोगश्रवणात् एकैव सर्वत्र ब्रह्मविद्या इति सङ्कीर्येत एष धर्मः। तत्र पुनः साङ्कर्यं स्यात्, सङ्कीर्येत, साङ्कर्यं प्राप्येत। कथम् इत्युक्ते तेषामेव एतां ब्रह्मविद्यां वदेत इत्यस्ति। ब्रह्मविद्यां एतेषां कृते एव उपदिशेत् ये शिरोव्रतं विधिवत् अनुष्ठितवन्तः, तान् प्रत्येव इमां ब्रह्मविद्यां वदेत् इत्यपि वर्तते। तर्हि ब्रह्मविद्यासंयोगश्रवणात् ब्रह्मविद्यायाः सम्बन्धः ज्ञायते, केवलम् अध्ययनस्य सम्बन्धः इति न।
ब्रह्मविद्यायाः अपि सम्बन्धः ज्ञायते किल। तर्हि एकैव सर्वत्र ब्रह्मविद्या इति कथमुच्यते? एकैव ब्रह्मविद्या इत्युक्ते साङ्कर्यं भविष्यति। इयं च मुण्डकविद्या, मुण्डकोक्ता या विद्या सा केषां कृते उपदेष्टव्या? यैः शिरोव्रतं चीर्णं नाम कृतम् अनुष्ठितं तेषां कृते एव वक्तव्या इति कथनेन विद्याभेदः खलु ज्ञायते। तद्गतं सः सम्बन्धः इदानीं नास्ति। इदमन्यत् पञ्चाग्निविद्याविचारः समाप्तः। बृहदारण्यकयोर्विषयः भिन्नं भिन्नं फलमुच्यते मम। पञ्चाग्निविद्या उपासनम् अन्यत्, मध्ये प्राणोपासनविषये विचारः आगतः। इदं तु अन्यत्, भिन्नभिन्नस्थलेषु चिन्त्यते, भिन्नभिन्नेषु उपासनेषु तत्र एवम् उक्तम् अत्र एवम् उक्तम् इति। पञ्चाग्निविद्याविचारः न समाप्तः। इदानीं किमुच्यते? मुण्डकोपनिषदि आथर्वणिकानाम् उपनिषदि शिरोव्रतमिति किञ्चित् विहितमस्ति। तर्हि तत्र या ब्रह्मविद्या उक्ता सा तत्रैव, अन्यत्र अन्या एव ब्रह्मविद्या इति वक्तव्यम् इति। पञ्चाग्निविद्यायाः सम्बन्धो न। अत्र समाधानमुच्यते न तत्रापि एताम् इति प्रकृतप्रत्यवमर्शात्। प्रकृता एव ब्रह्मविद्या अत्र परामर्श्यते। प्रकृतत्वं च ब्रह्मविद्यायाः ग्रन्थविशेषापेक्षम् इति संयोग्येव एष धर्मः। ग्रन्थविशेषापेक्षम् इत्युक्ते अत्र व्याख्याने पश्यन्तु। अत्र पूर्वपक्षमपि पठामि एकवारं, सम्यक् लिखितम्। ननु नैतदचीर्णं व्रतः अधीते इति वचनानुसारेण समाचारग्रन्थगतः इदमपि वेदव्रतत्वेन व्याख्यातम् इति वचनानुसारे समाचारग्रन्थगत इदमपि वेदव्रतत्वेन व्याख्यातम् इति वचनानुसारेण च भवतु शिरोव्रतस्य अध्ययनाङ्गत्वम्। इदमेव आथर्वण वाजसेनेयक गत अक्षरविद्यायाः एकत्वेन उपपद्यते। अक्षरविद्या इति एकम् उपासनमिति चिन्त्यताम्। इयम् अक्षरविद्या मुण्डकेपि अस्ति, अन्यत्रापि वर्तते। इयम् एका वा भिन्ना वा इति विचार्यते। अवगतं वा? पञ्चाग्निविद्याम् अक्षरविद्या, अक्षरविद्या कुत्र अस्ति? अक्षरोपासनं कुत्र अस्ति? बृहदारण्यके छान्दोग्ये च वर्तते, एवं मुण्डकोपनिषदि च अस्ति। मुण्डकोपनिषदि किं जातं? शिरोव्रतम् इत्येकम् अधिकं विहितम्, अन्यत्र नास्ति। भिन्नं ज्ञायते खलु, स्पष्टम्। एवं शङ्का जायते। इदमेव वाजसेनेयकशाखा गत अक्षरविद्यायाः एकत्वेनोपपद्यते। न ह्येकैव विद्या शिरोव्रतयुक्ता अध्ययनगृहीता सति फलजननसमर्था तदभावेपि फलजननसमर्था इति विरुद्धरूपान्वयिनी अवगन्तुम् इति। इत्युक्ते शिरोव्रतरूप अङ्गं विनापि फलं भवति, तेन सह अपि फलं भवति इति कथं युज्यते? यदि तु आथर्वणिकानां शिरोव्रतविशिष्ट अध्ययनपूर्विकैव फलवती विद्या अन्येषां तदभावेपि व्यवस्थितविकल्पान् व्युपगमात् न विरोधः कदापि। पश्यन्तु, मध्ये एका उपरि कोटिः, तत्र व्यवस्थितविकल्पः आश्रीयताम्। आथर्वणिकानां तु शिरोव्रतं विना फलं न भवति, अन्येषां तद् विनापि फलं भवति इत्युच्यताम्। इति चेत् तदापि तेषामेव एतां ब्रह्मविद्यां वदेत इति वाक्येन साक्षात् ब्रह्मविद्याङ्गत्वेन तस्य अवगम्यते। तेषामेव एतां ब्रह्मविद्यां वदेत इत्यपि अस्ति। एतेषामेव, अन्येषाम् इयं विद्या न दद्या। ये शिरोव्रतं गृहीतवन्तः तेषामेव इमां ब्रह्मविद्यां वदेत्, न अन्येषाम् इत्यस्ति। तर्हि इयं ब्रह्मविद्या अत्रैव एतच्छाखीयानामेव, न अन्येषाम् इति ज्ञायते। तेन इयं अक्षरविद्या, इयं नाम माण्डूक्ये आथर्वणिकानाम् उपनिषदि पठिता ब्रह्म अक्षरविद्या अन्यैव इति किल ज्ञायते इति शङ्का। तेषामेव एतां ब्रह्मविद्यां वदेत इति वाक्येन साक्षात् ब्रह्मविद्याङ्गत्वेन तस्य सा अवगम्यते। अतः कथं विद्यैक्यम् इति शङ्कते नन्विति। स्पष्टः खलु? सङ्गीर्येत इति न च शङ्करः शक्यते उपगन्तुं शिरोव्रतस्य आथर्वणिकमात्राधिकारिकत्वात्। अतः विद्याभेद एव
परिहाराय उपगन्तव्यः इति शङ्का। आम् तत्र समाधानं ग्रन्थविशेषापेक्षमिति। किं समाधानमुक्तं भाष्ये तत्रापि एताम् इति प्रकृतप्रत्यवमर्शा प्रकृतत्वं च ब्रह्मविद्यायाः ग्रन्थविशेषापेक्षमिति ग्रन्थविशेषसंयोग्येव एष धर्मः। किमुक्तमित्युक्ते तथा च आधर्वणोपनिषत्प्रतिपाद्यत्वेन एव रूपेण शिरोवृतस्य ब्रह्मविद्याङ्गत्वं न स्वरूपेण इति पर्यवस्यति। अक्षरविद्यायाः स्वरूपेण ब्रह्मविद्याङ्गत्वं नास्ति। अक्षरविद्यायाः न शिरोवृतस्य अक्षरविद्याङ्गत्वम् अक्षरविद्यात्वेन रूपेण न आधर्वणिकानुष्ठेय अक्षरविद्यात्वेन इत्येव पूर्वम् उक्तमेव इदम्। अधर्वणोपनिषत्प्रतिपाद्यत्वेनैव रूपेण शिरोवृतस्य ब्रह्मविद्याङ्गत्वं पश्यतु। आधर्वणोपनिषत्प्रतिपाद्यत्वेन रूपेण एकैव अक्षरविद्या आधर्वणिकोपनिषदि अपि प्रतिपादिता अन्यत्रापि प्रतिपादिता इति मन्यता। इदानीम् अक्षरविद्यायाः अङ्गं शिरोवृतम् अथवा शिरोवृताङ्गकत्वम् अक्षरविद्यायाम् अस्ति। केन रूपेण अक्षरविद्यात्वेन रूपेण न, किन्तु आधर्वणोपनिषत् प्रतिपाद्य अक्षरविद्यात्वेन विशिष्टविद्यात्वेन रूपेणैव तस्य एतदङ्गकत्वं न स्वरूपेण इति पर्यवस्यति। एवञ्च अध्ययनोपायाम् अक्षरविद्यां ये सम्पादयन्ति तेषामेव शिरोवृतापेक्षा नान्येषाम् इति न सर्वेषां तदपेक्षा। पश्यन्तु एतदुपनिषदध्ययन उपायाम् विद्याम् एताम् उपनिषदं पठित्वा कर्तव्या या अक्षरविद्या एका एव। परन्तु एवं ये कुर्वन्ति तच्छाखिनां तेषां शिरोवृतापेक्षा वर्तते अन्येषां न इत्येव। अतो न विद्याभेदः एकस्यामेव विद्यायां शिरोवृत तदभावयोः व्यवस्थया उपपत्तिः। शिरोवृतम् आधर्वणिकानामेव नान्येषामिति व्यवस्थापि तस्य अध्ययनविशेषसंयोगादेव उपपादनीया इत्यभिप्रेत्याः न अभिप्रेत्याः तथैव अयमपि धर्मः इति। पश्यतु, शिरोवृतम् आधर्वणिकानामेव नान्येषामिति व्यवस्था अपि तस्य अध्ययनविशेषसंयोगादेव इयं व्यवस्था इष्यते। कुतः अध्ययनविशेषसंयोगः अध्ययनविशेषः एतच्छाखाध्ययनम् अध्ययनविशेषः तत्सम्बन्धित्वेन उक्तम् इति कृत्वा तथा वक्तव्यम् इति। सववच्च तन्नियमः सूत्रे सववत् न कर्तव्यमिति न कर्तव्यं तदेव इत्येव निर्णयः जातः। न कर्तव्यं तत् स्वशाखाध्ययनं न भवति किल, नियमाध्ययनं नास्ति, अतः न कर्तव्यं नापेक्षितम् इत्येव। सववच्च तन्नियमः इति सूत्रे अस्ति। सववच्च तन्नियमः इति निदर्शननिर्देशः। निदर्शनं दृष्टान्तः अत्र निर्दिश्यते। यथा च सवाः सप्त सौर्यादयः शतौदनपर्यन्ताः वेदान्तरोदितत्रेताग्नि अभिसम्बन्धात् आधर्वणोदित एकाग्नि अभिसम्बन्धात् च आधर्वणिकानामिव नियम्यन्ते। तथैव अयमपि धर्मः स्वाध्यायविशेषसम्बन्धात् तत्रैव नियम्यते। तस्मादप्यनवद्यं तद्विद्यैकत्वम् इति। तावदेव। एकः दृष्टान्तः उक्तः। इह किमपि नास्ति, दृष्टान्तः कर्म आदाय कर्मस्थलमादाय उपासनायाः कृते दृष्टान्तः उक्तः। यथा च सवाः सप्तसौर्यादयः शतौदनपर्यन्ताः वेदान्तरोदितत्रेताग्न्यभिसम्बन्धा वेदान्तरे त्रेताग्निसम्बन्धेन पठिताः
त्रेताग्निः एकाग्निः त्रेताग्निः आहिताग्नीनां त्रयः अग्नयः अन्येषाम् अन्ये तु एकाग्नयः तर्हि वेदान्तरोदितत्रेताग्न्यभिसम्बन्धात् वेदान्तरे अन्यस्मिन् वेदे एवं भिन्ने भिन्ने वेदे त्रेताग्न्यभिसम्बन्धेन एते उक्ताः भवन्ति आधर्वणो त्रेताग्नि अनभिसम्बन्धात् सत्यम् अन्यथा पठितम् त्रेताग्निसम्बन्धं विना पठिताः आधर्वणोदित एकाग्न्यभिसम्बन्धात् च आधर्वणिकानामेव नियम्यन्ते सम्यक् त्रेताग्नि अनभिसम्बन्धात् वेदान्तरोदित त्रेताग्नि अनभिसम्बन्धात् आधर्वणोदित एकाग्निसम्बन्धात् तर्हि विरोधः एव नास्ति मया कश्चन विरोधमादाय उच्यते वा इति शङ्कितं तथा नास्ति सम्यक् न श्रूयते इदानीं किञ्चित् एवं वा श्रुतिः अल्पा एकवारं त्यक्त्वा क्रियते वा तर्हि वेदान्तर उदित त्रेताग्नि अनभिसम्बन्धात् त्रेताग्निसम्बन्धं विना उक्ताः वेदान्तरे आधर्वणोदित एकाग्नि अभिसम्बन्धात् च आधर्वणोपनिषत् अथर्वणवेदे अथर्ववेदे तत्रापि एकाग्नि अभिसम्बन्धात् च आधर्वणिकानामेव नियम्यन्ते एते सवाः एतेषामेव न अन्येषां सवाः इति विशेषाः एतेषामेव भवन्ति न अन्येषां तथैव अयमपि धर्मः किमपि नास्ति एकम् एतेषामेव शाखिनाम् इति किञ्चित् कर्म विहितमस्ति तदन्यैः कर्तव्यम् इति नास्ति एवं रीत्या बहूनि कर्माणि दृश्यन्ते इति तथैव अयमपि धर्मः स्वाध्यायविशेषसम्बद्धात् तत्रैव नियम्यते स्वाध्यायविशेषः स्वशाखा तदीया एव शाखा खलु सा शाखा अन्यैः नियमेन पठनीया इति नास्ति तर्हि तेषामेव इदम् इति नियम्यते तस्मादप्यनवद्यं विद्यैकत्वं दर्शयति च वेदोऽपि विद्यैकत्वं सर्ववेदान्तेषु विद्यैकत्वोपदेशात् विद्यैकत्वं सर्ववेदान्तेषु उत्सर्गतः वेदोऽपि दर्शयति इति दर्शयति च वेदोऽपि विद्यैकत्वं वेदस्वयमेव उत्सर्गतः विद्यायाः एकत्वं दर्शयति सर्ववेदान्तेषु वेद्यैकत्वोपदेशः तत्र वेद्यैकत्वे विद्यैकत्वम् इति नियमः अयमेव उत्सर्गः वेद्यं यदि एकं तर्हि विद्या एका अयं नियमः निर्गुणविद्यामादाय उपनिषदि उक्ताः न्यायस्तु समानः निर्गुणविद्या वा भवतु सगुणविद्या वा भवतु सगुणविद्या नाम उपासना सगुणविद्या वा भवतु निर्गुणविद्या वा भवतु वेद्यस्य एकत्वे विद्या एका इति उत्सर्गः वर्तते इदं निर्गुणविद्यामादाय उपनिषद्येव उच्यते सर्वे वेदा यत्पदमामनन्ति तपांसि सर्वाणि च यद्वदन्ति इति तथा एतं केव बहुविधाः महत्युक्ते मीमांसन्ते एतम् अग्नौ आध्वर्यवः एतं महामृते छन्दोगाः इति च एतम् इति वर्तते खलु एतं केव बहुविधाः महत्युक्ते मीमांसन्ते एतमेव अन्येपि वदन्ति इति आशयः तथा महद्भयं वज्रमुद्यतम् इति काठके उक्तस्य ईश्वरगुणस्य भयहेतुत्वस्य तैत्तिरीयके वेददर्शननिन्दायै परामर्शो दृश्यते यथा ह्येव इह एतस्मिन् उदरमन्तरं कुरुते अथ तस्य भयं भवति तत्त्वेन भयं विदुषः अमन्वानस्य इति तत्त्वेव भयं तत्तु एव भयं तदेव भयं तत्त्वेव भयं विदुषः अमन्वानस्य इति अमन्वानस्य तत्त्वज्ञानरहितस्य भयं तदेव भवति एवञ्च भयहेतुत्वेन एकत्र परमात्मा वर्णितः अन्यत्रापि तथैव वर्ण्यते इति तथा वाजसनेयिके प्रादेशमात्रसम्पादितस्य वैश्वानरस्य छान्दोग्ये सिद्धवदुपादानं यस्त्वेतमेवं प्रादेशमात्रम् अभिमानम् आत्मानं वैश्वानरमुपास्ते इति अत्र किं भवति यस्त्वेतमेवं प्रादेशमात्रम् अभिमानम् आत्मानमिति अन्यत्र उक्तस्य अनुवाद इव बृहदारण्यके उक्तस्य वैश्वानरस्य स्वरूपं तथैव अनूद्यते छान्दोग्ये सिद्धवदुपादानं एतत् सर्वं दृश्यते तथा
सर्ववेदान्तप्रत्ययत्वेन अन्यत्र विहितानाम् उक्तादीनाम् अन्यत्र उपासनविधानाय उपादान प्रायदर्शनन्यायेन उपासनानामपि सर्ववेदान्तप्रत्ययत्वसिद्धिः। सर्ववेदान्तप्रत्ययत्वेन सर्ववेदान्तेषु एकत्वेन प्रत्यभिज्ञायमानत्वात् अन्यत्र विहितानाम् उक्तादीनाम् अन्यत्र उपासनाविधानाय उपादानात् प्रायदर्शनन्यायेन उपासनानामपि सर्ववेदान्तप्रत्ययत्वसिद्धिः। किमुक्तम्? शाखाभेदो वर्तते इति कृत्वा एतेषाम् उक्तादीनां भेदो नास्ति। एवं तत्सन्दर्भे पठितानाम् उपासनानामपि शाखाभेदेन भेदो नास्ति। न एकत्वेन प्रतिभिज्ञानं यदा अस्ति तदा कतिपयगुणवैलक्षण्येपि भेदो न कल्पनीयः इति न्यायः उक्तः तावदेव। अन्यत्र विहितानामपि उपासनार्थमेव उक्तिः वर्तते खलु, अतः तस्य उपसंहारः कर्तव्यः। यदा विद्यैकत्वं ज्ञायते तदानीम् अन्यत्र अनुक्ताः ये अंशाः अन्यत्र दृश्यन्ते तेषां सम्बन्धः कर्तव्यः, उपसंहारः कर्तव्यः इति निर्णेतुं शक्यते। प्रायदर्शनन्यायेन इत्युक्ते प्रायेण तदेव दृश्यते इति न्यायः। प्रायदर्शनमिति उपक्रमे दर्शनम् इत्यपि योजयितुं शक्यते। उपक्रमः प्रायः। उपक्रमे दर्शनम् इति मास्तु, उपक्रमे दर्शनम् इति मास्तु, एकरूपेण दर्शनं प्रायदर्शनं नाम एकरूपेण दर्शनं। तर्हि एकरूपेण दृश्यते चेत् एकम् इति निर्णीयते, प्रत्यभिज्ञा भवति इत्यर्थः। तदानीं प्रत्यभिज्ञायां सत्यां क्वचित् अश्रुतमपि अन्यस्मात् सङ्गृहीतुं शक्यते इति सर्ववेदान्तप्रत्ययत्वसिद्धिः इति एकम् अधिकरणम्। अग्रिमम् अधिकरणम् उपसंहारः अर्थाभेदात् विधिशेषवत् समाने च इति। उपसंहारः अर्थाभेदात् विधिशेषवत् समाने च इति। इदं प्रयोजनसूत्रम्। इदमेकम् अधिकरणं, परन्तु वस्तुगत्या किं भवति, पूर्वाधिकरणे यद् निर्णीतं तस्य प्रयोजनं वक्तुम् इदम् अधिकरणम्, इदं सूत्रम् आगतम्। पूर्वाधिकरणे यद् निर्णीतं तस्य प्रयोजनं किम्? विद्यायाः एक न तथा न। पूर्वाधिकरणे किं निर्णीतं? प्रत्यभिज्ञायां सत्यां कतिपयगुण भेदेपि उपासनम् एकम् इति निर्णेतव्यम्। अयं न्यायः उक्तः। उपास्य प्रत्यभिज्ञायां सत्यां भूयसां गुणानाम् ऐक्येन उपास्य प्रत्यभिज्ञायां सत्यां कतिपयगुणवैलक्षण्येपि उपासनम् एकम् इति निर्णेतव्यम्। अयमेव इदानीं पूर्वाधिकरणे उक्तः विषयः, समर्थितः विषयः। एवम् उपासन ऐक्यनिर्णयस्य किं फलम्? उपासन ऐक्यं निर्णीयते चेत् किं फलं तस्य? किं फलम्? एकत्र अश्रुताः गुणाः अन्यत्र यदा श्रूयन्ते तेषाम् अत्र उपसंहारः कर्तव्यः। इदं फलम् उपासन ऐक्ये निर्णीते। तत्र पश्यन्तु, यागेषु मध्ये विकृतिभावो निर्णीयते मन्यताम्। प्रकृतिविकृतिभावे निर्णीते किं फलम्? अतिदेशो भवति। तदेव प्रकृतिविकृतिभावे निर्णीते अतिदेशो भवति उच्यते खलु। तद्वदेव उपासन ऐक्ये निर्णीते एकत्र अश्रुताः गुणाः अन्यत्र श्रूयन्ते चेत् तेषाम् अत्र सङ्ग्रहः कर्तव्यः भवति इति निर्णयः क्रियते इति फलम्।
अतिदेश गुणोपसंहारो नाम अतिदेशो न गुणोपसंहारस्य अतिदेशस्य कः भेदः प्रथमतः अतिदेशः कुत्र भवति इत्युक्ते कर्मभेदे निर्णीते सति वा कर्म ऐक्ये सति अतिदेशः इति नोच्यते भिन्नं कर्म भिन्ने कर्मणि अतिदेशः अत्र तथा न उपासनम् एकमेव चेत् अन्यत्र श्रुतम् अन्यत्र योजनीयं लौकिकन्यायः अयं कथं लौकिकन्यायः इत्युक्ते एक एव देवदत्तः कस्मिंश्चित् देशे कतिपयगुणविशिष्टत्वेन प्रसिद्धः स एव अन्यस्मिन् देशे अन्यादृशगुणविशिष्टत्वेन प्रसिद्धः देवदत्तस्तु एक एव इति यदा निर्णीयते तर्हि देवदत्तः कीदृशः इति पृष्टे अस्माभिः किं कर्तव्यं यत्र यत्र देशे तस्य ये गुणाः प्रसिद्धाः तत्सर्वं सङ्गृह्य वक्तव्यं खलु गुणो वा दोषो वा अयम् एतादृशः इति कुत्रचित् प्रसिद्धिरस्ति अयम् एतादृशः इति अन्यत्र वर्तते सः पुरुषः एक एव इति यदा केनचित् प्रमाणेन निर्णीयते तर्हि इदानीं देवदत्तः कीदृशः इति पृष्टे यत्र यत्र यद्यत् तस्य प्रसिद्धं सर्वं योजयित्वा वक्तव्यं खलु सर्वं योजयित्वा तस्य स्वरूपं निर्णेतव्यं तद्वदेव उपासनम् एकम् इति यदा निर्णीयते तदा अश्रुताः एकत्र अश्रुताः अपि गुणाः अन्यत्र श्रुताश्चेत् तेषाम् उपसंहारो भवति इति इदम् उपासन ऐक्यनिर्णयस्य फलम् इदं फलं प्रतिपादयितुम् एकम् अधिकरणम् आगतम् उपसंहारः अर्थाभेदात् विधिशेषवत् समाने च इति अर्थाभेदात् उपास्य ऐक्यात् किं भवति उपसंहारो भवति उपसंहारो नाम सङ्ग्रहः अश्रुतस्यापि संयोजनं भवति इति इदानीं भाष्यं पठामि स्थिते च एवं सर्ववेदान्तप्रत्ययत्वे सर्वविज्ञानानाम् अन्यत्र उदितानां विज्ञानगुणानाम् अन्यत्रापि समाने विज्ञाने उपसंहारो भवति अन्यत्र उदितानां विज्ञानगुणानां विज्ञानगुणाः नाम उपासनाङ्गम् तेषाम् अन्यत्रापि समाने विज्ञाने उपसंहारो भवति समानत्वम् ऐक्यं निर्णीतं चेत् उपसंहारो भवति अर्थाभेदात् य एव हि तेषां गुणानाम् एकत्रार्थः विशिष्टविज्ञानोपकारः स एव अन्यत्रापि सम्यक् अत्र सूत्रे अर्थशब्दस्य प्रयोजनमित्यर्थः प्रयोजन इत्यादिति अर्थाभेदात् य एव हि तेषां गुणानाम् एकत्र अर्थः एकत्र उपयोगः उपकारः उपासनां प्रति उपकारः यः वर्तते विशिष्टविज्ञानोपकारः विशिष्टविज्ञानं नाम उपासनं विशिष्टविज्ञानं प्रति यः उपकारः एकत्र क्रियते स एव उपकारः अन्यत्रापि कर्तव्यः एवम् अन्यत्रापि उभयत्रापि तदेव एकं विज्ञानं तस्मात् उपसंहारः उभयत्रापि विज्ञानम् एकमेव इति कृत्वा उपसंहारो भवति विधिशेषवत् इति दृष्टान्तः यथा हि विधिशेषाणाम् अग्निहोत्रादिधर्माणां तदेव एकम् अग्निहोत्रादिकर्म सर्वत्र इति अर्थाभेदात् उपसंहरणम् एवमिहापि इदं पूर्वमेव उक्तं भिन्नभिन्नशाखायां यदा अग्निहोत्रं विधीयते इदम् अग्निहोत्रम् एकमेव इति यदा निर्णयो भवति तर्हि एकस्यां शाखायाम् अश्रुतान्यपि अङ्गानि शाखान्तरे पठितानि अत्र उपसंहारन्यायेन आनीयन्ते एव अयम् अतिदेशो न कर्मणः एकत्वात् कर्म सर्वत्र इति अर्थाभेदात् उपसंहरणम् एवम् इहापि सूत्रस्य योजनं जातं वा उपसंहारः अर्थाभेदात् विधिशेषवत् अग्निहोत्रादिविधि विधिशब्देन अग्निहोत्रादिकं विधेयं ग्राह्यम् विधेयं मास्तु विधिशेषाणाम् अग्निहोत्रादिधर्माणां न तथा न अर्थवादः इति न अत्र विवक्षा सत्यं मया पूर्वोक्तरीत्या विधिशब्देन विधेयं ग्राह्यं प्रधानम् इत्यर्थः विधिशब्देन प्रधानं गृह्यते विधीयते इति विधिः विधेयम् इत्यर्थः प्रधानम् अग्निहोत्रं विधिशेषो नाम अग्निहोत्रस्य अङ्गानि इत्यर्थः
विधिशेषाणाम् अग्निहोत्रादिधर्माणां कथं भाष्यं कृतं पश्यन्तु। विधिशेषाणां विधिशब्देन विधेयम् अग्निहोत्रं प्रधानं विद्यते तत् शेषभूतानाम् अङ्गानां तदेव एकम् अग्निहोत्रादिकर्म सर्वत्र अर्थाभेदात् सर्वत्र इति अर्थाभेदात् उपसंहरणं भविष्यति अङ्गानाम् उपसंहारो भविष्यति। यदि हि विज्ञानभेदो भवेत् ततः निबद्धत्वात् गुणानां प्रकृतिविकारभावाभावाच्च न उपसंहारः विज्ञानैकत्वे तु ते न एवमिति। पश्यन्तु पूर्वपक्षे किं भवति यदि पूर्वपक्षेन तत्र विज्ञानभेदो न विज्ञान अभेदः यदि स्यात् पूर्वाधिकरणपूर्वपक्षे यदि विज्ञानभेदो भवेत् कतिपयगुणवैलक्षण्यमात्रेण विज्ञानं भिन्नं शाखाभेदेन विज्ञानं भिन्नं यदि उच्यते ततः विज्ञानान्तरनिबद्धत्वात् गुणानां प्रकृतिविकारभावाच्च न स्यादुपसंहारः। पश्यन्तु यदि विज्ञानं भिन्नं तदानीमपि तत्रत्यानि अङ्गानि अत्र लभ्यन्ते कदा यदि प्रकृतिविकारभावः स्यात्। यदि प्रकृतिविकृतिभावो भवेत् तर्हि विज्ञानस्य भिन्नत्वेपि इदमुपासनम् अन्यत् तदुपासनम् अन्यत् तथापि तदुपासनं प्रकृतिः एतदुपासनं तस्य विकृतिश्चेत् अङ्गानि विकृतौ आयान्ति इति अतिदेशः कल्पयितुं शक्यते। परन्तु अत्र प्रकृतिविकारभावोऽपि न वक्तुं शक्यते इति यदा स्थितिः तर्हि अङ्गानाम् अप्राप्तिरेव प्रकृतिविकारभावः उच्यताम् इत्युक्ते तत्र नियामकं वक्तव्यं। यत्र समग्राङ्गोपदेशः सा प्रकृतिः यदि एवं तथा किमपि स्यात् समग्र अङ्गविशिष्टम् एकमुपासनं विहितम् अन्यत्र तु कतिपय अङ्गविशिष्टम् इति मन्यताम् तर्हि अतिदेशः कर्तुं शक्येत तद् अस्य प्रकृतिः ज्ञानं। परन्तु प्रकृतिविकारभावे नियामकं वक्तव्यं तदपि यदि न वक्तुं शक्यते तर्हि प्रकृतिविकारभावोऽपि नास्ति इति कृत्वा उपसंहारः कर्तुं न शक्यते न स्यादुपसंहारः। तत्र किमर्थं प्रकृतिविकारभावो न भवति इत्यत्र व्याख्याने कश्चन अंशः उक्तः। विज्ञानानां न तथा प्रकृतिविकारभावः मानसप्रत्ययविशेषाणां तेषाम् आम्नादैरेव गुणैः अनुष्ठानस्य कर्तुं शक्यतया इति कर्तव्यताकाङ्क्षाराहित्येन तन्मूलचोदनालिङ्गादिकल्प्य अतिदेश अप्रवृत्तेः इति भावः। सम्यक् उक्तम्। अत्र विकृतियागे अङ्गाकाङ्क्षा भवति। प्रथमतः अङ्गानि विना अनुष्ठातुमेव न शक्यते इति स्थितिरस्ति। तत्र प्रधानं पठितमिति मन्यताम्। झटिति अङ्गाकाङ्क्षा भवति। सौर्यं चरुं नर्वपेत् ब्रह्मवर्चसकामः इत्युक्ते झटिति अङ्गाकाङ्क्षा भवति। कुतः अङ्गानि विना अनुष्ठातुं न शक्यते। तस्मात् अवश्यम् अङ्गापेक्षायां क्लुप्तोपकारकाणि यानि अङ्गानि प्रकृतौ वर्तन्ते तानि अतिरिच्यन्ते इति वक्तुं शक्यते। उपासनं तु तथा न। उपासनस्थले उपासनं नाम मानसिकवृत्तिविशेषः तस्य तु किमपि अङ्गम् इति नापेक्षिते। विषयः तत्र यदुपास्यम् उक्तं तदेव पर्याप्तं। तत्र तस्य केचन गुणाः अपेक्ष्यन्ते इति नास्ति। ज्ञायते खलु कथं कर्तव्यं तत् चिन्तनीयं तावदेव। कश्चन गुणः उक्तः खलु प्रधानमेव पर्याप्तं तस्य अङ्गानि इति नापेक्ष्यन्ते। किञ्चित् एतदुपास्यम् इति उक्तम् उपास्यतां तावदेव। कथं के गुणाः इति यदि उक्तं तर्हि तथा कुर्मः किमपि नोक्तं तर्हि तदेव उपास्यते तावदेव। अत्र नाम घटः उपास्यः इति उक्तमिति मन्यतां घटत्वेन चिन्त्यतां तावदेव। घटः उपास्यः कल्पनार्थम् उच्यते। घटम् उपासीत इति वाक्यं वक्तव्यं मन्यतां कर्तुं न शक्यते वा। घटम् उपासीत कर्तुं शक्यते। घटत्वेन घटः चिन्त्यते अदृष्टं भवति तावदेव। के गुणाः इति आकाङ्क्षा अस्ति वा। गुणाः केचित् पठिताश्चेत् तैः गुणैः घटः उपास्यताम्। यदि केऽपि गुणाः न पठिताः तर्हि तथैव तावदेव इति।
एवञ्च अङ्गाकाङ्क्षा इति काचन आकाङ्क्षा एव विशिष्य न जायते इति कृत्वा अत्र प्रकृतिविकारभावादिकं कल्पयितुं न शक्यते, अजदेशादिकं कल्पयितुं न शक्यते। एवञ्च प्रकृतिविकारभावः अतिदेशश्च यदि भवति तर्हि अत्र उपासनभेदे सत्यपि प्रकृतिभूतस्य उपासनस्य यानि अङ्गानि इत्युक्ते एव गुणाः ते विकृतिभूते उपासने अतिरिच्यन्ते इति वक्तुं शक्येत। परन्तु एवं तु नास्ति। तस्मात् एकत्र श्रुतानां गुणानाम् अन्यत्र सङ्ग्रहाय किम् उपासना ऐक्यमेव वक्तव्यं, गुणोपसंहारन्याय एव आश्रयणीयः इति उक्तम्। प्रकृतिविकारभावात् च न स्यात् उपसंहारः। विज्ञान एकत्वे तु न एवं। विज्ञान एकत्वे तु किं भवति? मया पूर्वोक्तलौकिकन्यायानुसारेण देवदत्तः तस्य के गुणाः इत्युक्ते सर्वं सङ्गृह्यते किल, तद्वत् विज्ञान एकत्वे तु न एवमिति। अस्यैव तु प्रयोजनसूत्रस्य प्रपञ्चः सर्वाभेदादित्यारभ्य भविष्यति। इदं प्रयोजनसूत्रम् इत्युक्तं। प्रयोजनं वक्तुम् इदं सूत्रम् आगतम्। अस्य किमर्थम् इदं प्रयोजनम् उक्तम् इत्युक्ते इतः परम् अधिकरणं पूर्णम् अधिकरणं न, अस्मिन् पादे सर्वाण्यधिकरणानि प्रायेण एतत् आदाय एव प्रवर्तमानानि भवन्ति। गुणोपसंहारः अस्ति वा न वा? विद्यैकत्वस्य प्रयोजनं गुणोपसंहारः सः कर्तव्यो न वा इति विचाराय एव समग्रः इदानीं पादः प्रवर्तते इति कृत्वा अस्यैव प्रपञ्चः अग्रे भविष्यति, अस्यैव विस्तारः भविष्यति इति। एवमेकम् अधिकरणम्। अत्र इतोपि किञ्चित् विचारणीयमस्ति। अस्मिन् अधिकरणे इदं किमर्थम् अधिकरणान्तरं कृतं? पूर्वाधिकरणस्यैव अन्ते नाम किं भवति? अधिकरणस्य अङ्गं विषयः पूर्वपक्षः सिद्धान्तः प्रयोजनम् इत्युच्यते। प्रायेण प्रयोजनं सूत्रकारेण नोच्यते। सूत्रकारेण प्रयोजनम् उक्तं वा? अधिकरणे पूर्वपक्षे सिद्धान्ते च प्रयोजनभेदः कथम् इति तु सूत्रकारेण नोच्यते। तद् अस्माभिरेव स्वयम् ऊहनीयं। पूर्वपक्षे एवं भवति, सिद्धान्ते एवम् इति स्वयमेव अस्माभिः ऊहनीयम् इत्येव सम्प्रदायः। अत्र तु सूत्रकारः स्वयमेव प्रयोजनम् उक्तवान्, तावदेव। तस्मिन्नेव अधिकरणे योजनीयमिदं। सामान्यतः सूत्रकारो न वदति, अत्र तु उक्तवान्। अस्तु, तस्यैव अधिकरणस्य तस्मिन्नेव पूर्वाधिकरणे एव इदमपि योजयितुं शक्यते स्म, परन्तु पृथक् अधिकरणम् इति कृतं। तत् कुतः इत्युक्ते इदमेव कारणं, तत्र किञ्चित् अधिकम् आलोचनीयमस्ति इति। इदं प्रयोजनम् अत्र भवति वा न वा इति पुनः विप्रतिपत्तिः कर्तव्या। तदुच्यते, व्याख्याने वर्तते। अत एव पश्यन्तु, सूत्रकारः सामान्यतः प्रयोजनं न सूत्रयति, परन्तु अत्र सूत्रितवान् इदं प्रयोजनम् इति। अनेनैव ज्ञायते अत्र काचन अधिकाशङ्का कर्तव्या इति। इदं प्रयोजनं यत् प्रयोजनं विवक्षितं पूर्वाधिकरणविचारस्य, यत् प्रयोजनं विवक्षितं तदेव प्रयोजनं सम्भवति वा न वा इति कश्चित् विचारः कर्तव्यः अस्ति। तस्य विचारस्य प्रसक्तिरस्ति इति कृत्वा इदं प्रयोजनं न भवति। विद्यैकत्वे सत्यपि गुणोपसंहारो न भवति इति पूर्वपक्षं कृत्वा तथा न, गुणोपसंहारो भवति इति सिद्धान्तः कर्तव्यः इति एकः विचारः अपेक्षते। एतदर्थमेव सूत्रकारः अधिकरणान्तरं कृतवान् इति। अत एव अस्माभिः इदं सूत्रम् अधिकरणान्तरत्वेन परिगण्यते इति अभिप्रायः। कथं तर्हि, कः अत्र पूर्वपक्षः कर्तव्यः इति इदानीम् उच्यते, व्याख्याने वर्तते, पश्यन्तु। अत्रेयं शङ्का। अस्तु शाखाभेदेन दहरशाण्डिल्यादिविद्यानाम् ऐक्यम्। अस्तु, अथापि शाखान्तरोक्ताः गुणाः अन्यत्र न उपसंहरणीयाः। गुणोपसंहारो न कर्तव्यः। यदि हि शाखान्तरोक्तानां गुणानां शाखान्तरे उपसंहारः श्रुतिसम्मतो भवेत्, तदा एकस्यां शाखायां ये गुणाः उक्ताः तेषु मध्ये कमपि गुणं शाखान्तरे तस्याम् उपासनायां न प्रतिपादयेत्, उपसंहारसम्भवात्। अपि तु अन्यत्र अनुक्तानेव गुणान् प्रतिपादयेत्। तथा च सम्भवदुपासनान्तराणामपि गुणानां
प्रतिपादनम् अनुपसंहारं द्योतयति इति पश्यन्तु यदि एकत्र उक्ताः गुणाः अन्यत्रापि उपसंहर्तव्याः इति श्रुतेरभिप्रायः स्यात् तर्हि श्रुतिः किं कुर्यात् एकस्यां शाखायां पठितान् गुणान् अन्यत्र न पठेत् कुतः न्यायेनैव आयाति खलु एवं यथा पश्यन्तु प्रकृतिविकृतिभावः निर्णीयते द्वयोः कर्मणोः तत्र प्रकृतितः अतिदेष्टुं शक्यानि अङ्गानि अतिदेशेनैव प्राप्तुं शक्नुवन्ति इति स्थिते अत्र विकृतौ पुनः पठितं चेत् किं कर्तव्यं किञ्चित् अधिकं चिन्तनीयमस्ति इदं तत्र अतिदेशो नास्ति इति तत्र आद्यभागन्यायः इत्युच्यते पुनः पठनं व्यर्थम् अतिदेशेनैव सम्भवत्प्राप्तिकानि अङ्गानि भवन्ति तर्हि पुनः पाठो न कर्तव्यः विकृतौ तत्र अतिदेशेन येषाम् अङ्गानां प्राप्तिर्न भवति स एव पठनीया तान्येव अङ्गानि पठनीयानि न अन्यानि अङ्गानि इयं मर्यादा दृश्यते यदि अतिदेशेन सम्भवत्प्राप्तिकमेव अङ्गं पुनः पठ्यते तर्हि तद् किञ्चित् अन्यत् चिन्त्यते अतिदेशो न भवति इति चिन्त्यते न नीयते सत्यं तर्हि किञ्चित् किं कृतं तत्र उपसंहारार्थं तत्र इति उक्तं एवं नाम अनारभ्यातीतं यद् वाक्यं सप्तदशाब्देन वाक्यं तत्तु विकृतावेव निवेशनीयं यतोहि विकृतौ तस्य पाठः श्रूयते सत्यं सत्यं तदर्थमेव तर्हि किं जातम् अस्य सामान्यतश्रुतस्य विशेषे सङ्कोचः कर्तव्यः एतदर्थं विशेषे सङ्कोचः कर्तव्यः तर्हि अत्र वैलक्षण्यमस्ति तत्र यत्र श्रुतं तत्र तस्य सम्बन्धः एव नास्ति सप्तदशसामधेयेन अनुब्रूयात् अनारभ्यादितम् अनारभ्यतुल्यं जातम् अनारभ्यादितवाक्यं न वस्तुतः तत्तुल्यं जातं यत्र तत् पठितं तत्र तस्य सम्बन्धो नास्ति सत्यम् अनारभ्यादितमेव सत्यम् अनारभ्यादितस्य यत्र सम्बन्धः कर्तव्यः तत्रैव नीतं तत् यत्र श्रुतम् अनारभ्यादितं खलु तत् भवता इदं मास्तु इदं नोच्यताम् ऊषानुमन्त्रणमन्त्राः उच्यन्ते ऊषानुमन्त्रणमन्त्राः उच्यन्ते तद् सम्यक् अस्ति इतोपि ऊषानुमन्त्रणं काकटिः इत्युक्तौ अन्यत्र पठिताः तत्र सम्बन्धम् अनत्वा यत्र पूषा देवता वर्तते तद्देवताकयागे सम्बध्यन्ते सत्यं तदेव उक्तं मया तदर्थमेव मया उक्तं यत्र ऊषदेवता श्रुता तत्र तस्य सम्बन्धः कल्प्यते परन्तु इदानीं यत्र प्रकृतौ नाम विकृतौ किञ्चित् अङ्गं पठितं तत् नाम प्रकृतौ किञ्चित् अङ्गं पठितं पुनः विकृतमपि तत् पठितं चेत् तत् व्यर्थं जातम् इति एवं सत्यं व्यर्थमित्येव अस्तु तद् उदाहरणं किमस्ति इति आद्यभागो यजति इति गृहमेधीये श्रुतम् आद्यभागो यजति इति गृहमेधीय इष्टिः यदि दर्शपूर्णमासविकृतिः स्यात् तर्हि प्रकृतितः एव आद्यभागयोः प्राप्तिः सम्भवति एवं नाम विकृतित्वमेव न स्वीक्रियते खलु गृहमेधीया तु अपूर्वा इष्टिः इति कथं निर्णीतं तत् एतदन्यथानुपत्या एव निर्णीतम् यदि प्रकृतिविकारभावः स्यात् तर्हि प्रकृतितः आद्यभागयोः प्राप्तिः सम्भवति किमर्थं तर्हि आद्यभागो इति पठितम् अतः किं कृतम् आद्यभागापेक्षया अन्यानि अङ्गानि अत्र न सन्ति अयम् अपूर्वो यागः अपूर्वो नाम अन्यप्रकृतिको न इत्येतं निर्णयपर्यन्तं गतं तथा कश्चित् निर्णयो भविष्यति अस्तु इदानीं पञ्चदशसामिधेयस्थले वा भवतु यत्र कुत्रापि पुनः पठनं यदि भवति तर्हि किञ्चित् सार्थक्यं वक्तव्यमेव केन केनापि रूपेण सार्थक्यं वक्तव्यम् अत्र च किं जातं यदि शाखान्तरे श्रुतानां गुणानां शाखान्तरे उपसंहारः स्वयमेव भविष्यति तर्हि शाखान्तरे पठिताः ये गुणाः ते पुनः शाखान्तरे न पठनीयाः वेदेन परन्तु दृश्यन्ते पठिताः दृश्यन्ते अनेन किं ज्ञायते व्यर्थं तत् ज्ञायते
ते गुणाः न उपसंह्रियन्ते उपसंहारन्यायः इति कश्चित् न्यायो नास्ति उपासनानाम् एकत्वेपि अन्यत्र श्रुतानां गुणानाम् अन्यत्र उपसंहारो नास्ति इति ज्ञायते स्पष्टं खलु इति न च शाखान्तरोक्तानां गुणानाम् अनुपसंहारे सर्वाङ्गजन्य उपकाराभावात् विद्या फलवती न भवेत् विनियोगानुसारेण तेषामपि गुणानाम् उपकारकत्वावगमात् इति वाच्यं पश्यन्तु पुनः एतद् परिशङ्का भवता उपासनम् एकमिति अङ्गीकृतं तथापि एकत्र श्रुताः गुणाः अन्यत्र नोपसंह्रियन्ते तर्हि तेषां गुणानां सम्बन्धं विनापि उपासनायाः फलं भविष्यति इति स्यात् तदा युक्तं खलु यदि तथा भवति तर्हि तेषां गुणानाम् उपकारकत्वमेव न स्यात् तेषां गुणानां सम्बन्धं विनापि अनुष्ठानं विनापि अत्र किं भवति गुणानाम् अनुष्ठानं नाम चिन्तनमेव उपासने गुणाः नाम प्रायेण उपास्याः विषयाः तेषाम् अनुष्ठानं तत् चिन्तनं तर्हि तत् चिन्तनं चिन्तनार्थमेव खलु इदानीम् उपसंहारः कर्तव्यः तत् चिन्तनं विनापि फलं भविष्यति इति यदि उच्यते अदृष्टं पूर्णं भविष्यति इति यदि उच्यते तर्हि तेषाम् उपकारकत्वमेव नास्ति इति स्यात् तस्मात् उपसंहारः कर्तव्यः इति प्राप्यते गुणानाम् अनुपसंहारे सर्वाङ्गजन्योपकाराभावात् विद्या फलवती न भवेत् विनियोगानुसारेण तेषामपि गुणानाम् उपकारकत्वावगमात् इति वाच्यं यतः पुनराम्नानानुसारेण एवं कल्प्यते प्रकारान्तरेण कल्पनां करिष्यामः किं यस्यां शाखायां यावन्तो गुणाः आम्नाताः तच्छाखिनां तस्याम् उपासनायां तावद्भिरेव गुणैः अखण्डोपकारनिष्पत्तिरिति एवं कल्पयामः अखण्डोपकारः क्रतुसाद्गुण्यमिति उपासना साद्गुण्यसिद्धिः परमादृष्टं परमापूर्वं सिद्ध्यति इति कल्पयामः सिद्ध्यति शाखाभेदेन तस्यां शाखायां तथा अस्यां शाखायाम् एवं पूर्वमेव आथर्वणिकानाम् एतद्विषये उक्तं खलु तद्वदेव कल्पने कः क्लेशः अवगतं वा जातम् एवं तच्छाखिनां तस्याम् उपासनायां तावन्तेव विशेषाः अपेक्षन्ते अन्यत्तु अन्येषाम् इति कल्पयितुं शक्यते अपि च शाखान्तरोक्तगुणानाम् उपसंहारे अस्यां शाखायां येन क्रमेण गुणाः अनुसन्धेयाः इति आम्नानतः अवगम्यते स क्रमोऽपि बाध्यस्य येन क्रमेण गुणाः अनुसन्धेयाः एकस्यां शाखायां विद्यमाने उपासने तेन क्रमेणैव यदि नियमो न स्यात् यदि गुणान्तर उपसंहारः यदि क्रियते इदानीम् अन्ये केचन गुणाः अन्यस्यां शाखायां पठिताः इति मन्यतां तेषां गुणानां कुत्र योजनं कर्तव्यं मध्ये मध्ये योजनं वा पूर्वं वा पश्चात् वा तत्र नियामकं वक्तव्यं यदि नियामकं नास्ति तर्हि यत्र कुत्रापि योज्यते तर्हि किं स्यात् क्रमोऽपि भज्येत केन क्रमेण चिन्तनं कर्तव्यम् इत्यपि न वक्तुं शक्येत अपि च शाखान्तरोक्तगुणानाम् उपसंहारे अस्यां शाखायां येन क्रमेण गुणाः अनुसन्धेयाः इति आम्नानतः अवगम्यते स क्रमोऽपि बाधितस्य मध्ये मध्ये अन्येषां गुणानां संयोजने सति गुणान्तरावापे क्रमवैपरीत्यावश्यं भावात् अतः अपि च इतोपि एकः दोषः वक्तुं शक्यते अनन्ताः शाखाः भवन्ति अनन्तासु शाखासु अनन्ताः गुणाः तत्र तत्र अन्ये गुणाः पठिताः यदि स्युः तेषां सर्वेषाम् उपसंहारं कृत्वा एव एकम् उपासनं कर्तव्यं तर्हि किं वयं सर्वशाखादर्शिनो वा वयं न सर्वशाखादर्शिनः तर्हि दर्शनाभावादेव तत्र कियन्तः अंशाः अनुसन्धेयाः इति नैव निर्णेतुं शक्यते इति कृत्वा गुणोपसंहारः नापेक्षते स्वस्य शाखायां यावन्तो गुणाः उपलभ्यन्ते तावद्भिर्गुणैः
उपासनं कर्तव्यं तावता तस्य फलं पूर्णं भविष्यति। अतः यद्यपि उपासनम् एकमेव भवतु तथापि तदेव उपासनं त्वया एतावदेव कर्तव्यम् एवमेव कर्तव्यं न तु अन्यत्र श्रुतानां गुणानाम् उपसंहारः कर्तव्यः इति पूर्वपक्षे प्राप्ते। एवं पूर्वपक्षः समीचीनः पूर्वपक्षः खलु। एवं पूर्वपक्षे प्राप्ते तथा न उपसंहारः कर्तव्य एव इति वक्तुम् इदमधिकरणम् आरभ्यते। इदानीम् उक्तानां प्रश्नानां परिहारः वक्तव्यः। अत्रायं परिहाराभिप्रायः किमपि भाष्ये नोक्तं योजनीयमस्माभिः। शाखान्तरोक्तानामेव गुणानां पुनः शाखान्तरे आम्नानं न उपसंहाराभावं गमयति। भवता किमुक्तं? शाखान्तरे उक्तानां गुणानां पुनः शाखान्तरे पठनं कृतं तद् व्यर्थं खलु। तस्मात् उपसंहारो नास्ति इत्येतत् सूचयति इति यदुक्तं तथा न। तद्धि शाखान्तराम्नातविद्याप्रत्यभिज्ञाद्वारा विद्यैक्यगमकम् इति। पश्यन्तु व्यर्थं चेदेव खलु इदं ज्ञापयितुं शक्यते। शाखान्तरे उक्तानां गुणानां पुनः शाखान्तरे पठनं यदि व्यर्थं स्यात् तर्हि व्यर्थतापरिहाराय किञ्चित् कल्पनीयं। किं कल्पनीयं तर्हि उपसंहारो नास्ति इत्येतत् कल्पनीयम् इति चेत् तथा न व्यर्थं न। कुतः? इदम् एकमेव उपासनम् इति ऐक्यं गमयितुं पुनः पठनम् इति वक्तुं शक्यते। तेषामेव गुणानाम् अत्र पुनः पाठः किमर्थं कृतः इत्युक्ते इदम् एकमेव उपासनम् इत्येतत् गमयितुं। तर्हि शाखान्तरे पठितानामेव गुणानां पुनः पाठस्तु व्यर्थो न सार्थकः। प्रत्यभिज्ञाद्वारा उपासन ऐक्यबोधनाय इदम् उपयुज्यते इति वक्तव्यम्। अवगतं वा? तर्हि आद्यभागो यदि इत्यत्र गृहमेधीयष्टौ पुनः पाठः तत्र कर्म ऐक्यं गमयितुम् इति वक्तुं शक्यते वा? नैव शक्यते। कुतः? तत्र प्रत्यभिज्ञा एव न भवति। एकस्य अङ्गस्य पाठेन प्रत्यभिज्ञा भवति वा? यदि तथा तदुद्दिष्टं स्यात् तर्हि भूयसाम् अङ्गानां पाठः कर्तव्यः। यत्किञ्चित् एकम् अङ्गं पठितम् इति कृत्वा ऐक्यप्रतिभिज्ञा भवति वा? न भवति। अतः तत्र रीतिरन्या। अत्र तु भूयसाम् अङ्गानां तत्र पठितानां गुणोपसंहारो इति भवति तर्हि पुनः पाठः किमर्थं? भोः पुनः पाठेनैव विद्यैक्यं ज्ञायते तदर्थम् इति वक्तव्यम्। अतः विद्यैक्यगमकम्। अतः तदभावे विद्यैक्यस्यैव अज्ञानेन गुणोपसंहारः सम्भवात् न सम्भवत्प्राप्तिकं तदाम्नानम्। अतः उपसंहारः कर्तव्य एव इति तदाम्नानं व्यर्थं न इति। नापि क्रमविरोधात् अनुपसंहारः। इदानीं भवता किमुक्तं? यदि उपसंहारः क्रियते तर्हि क्रमविरोधो भवति। केन केनपि क्रमेण एकेपि गुणाः चिन्तनीयाः इति भविष्यति इत्युक्ते न भवति। तत्र समाधानमुच्यते। क्रमो हि पाठक्रमाख्यसन्निधिविशेषप्रमाणकः पदार्थधर्मश्च। क्रमस्तु पदार्थधर्मः खलु। क्रमविरोधो भवतु इति इष्टापत्ति भवतु पाठाख्य पाठक्रमाख्यसन्निधिविशेषप्रमाणकः पाठक्रमेण खलु क्रमः इति कथं भवता ज्ञातं? पाठानुसारेण ज्ञातं। तद् दुर्बलं विच्छेदो भवतु इत्येव। विच्छेदो भवतु प्रयोगविच्छेदः इति न तथा न। यदि अन्ये नूतनाः गुणाः श्रूयन्ते अन्ते निवेशः कर्तव्यः। आगन्तूनाम् अन्ते निवेशः इति न्यायेन नूतनाः गुणाः शाखान्तरे पठ्यन्ते। इदम् उपासनम् एकमेव इति निर्णयः जातश्चेत् आगन्तूनाम् अन्ते निवेशः इति न्यायेन मध्ये मध्ये निवेशो मास्तु। प्रयोगविच्छेदवारणाय विक्षेपवारणाय प्रयोगविच्छेदो न विक्षेपः। यत्र कुत्रापि यथा कथञ्चित् निवेशः इत्युक्ते विक्षेपः स्यात्। अतः तदर्थम् आगन्तूनाम् अन्ते निवेशः इति न्यायेन अन्ते निवेशः क्रियतां। गुणानां क्लेशो नास्ति। अपि च क्रमः पदार्थधर्मः।
पदार्थास्तु प्राप्ताः उपास्य गुणाः पदार्थाः इदानीं ते प्राप्ताः तेषां क्रमस्तु भज्यते चेत् भज्यताम् इत्यपि वक्तुं शक्यते। गुणास्तु शाखान्तरगणगतश्रुत्यादिप्रमाणकाः क्रमधर्मिणश्च गुणास्तु क्रमं प्रति धर्मीभूताः क्रमस्तु धर्मभूताः धर्मिणोर्मध्ये धर्मिणः प्राबल्यम् इति न्यायः। अतः गुणोपसंहारानुसारेण क्रमबाध एव न्याय्यः इति क्रमं बाधित्वापि गुणोपसंहारः कर्तव्य एव इति। इयमेका शङ्का अवशिष्यते। अनेकशाखाः वर्तन्ते वयं तु सर्वशाखादर्शिनो न तर्हि कथम् अस्माभिः स्वयमेव गुणानां उपसंहारः कर्तुं शक्यते इत्युक्ते इदं कर्मकाण्डेपि तुल्यं कर्मकाण्डेपि एकत्र शाखायां श्रुतम् अग्निहोत्रं शाखान्तरे श्रुतम् अग्निहोत्रं च एकमेव भवति तर्हि तत्रत्यानि अङ्गानि अत्र आयान्ति इति तैरपि अङ्गीक्रियते। तर्हि कथम् इतोपि अन्यस्यां शाखायाम् अग्निहोत्रं पठितं स्यात् तत्रत्यानि अङ्गानि अस्माभिः कथं ज्ञायन्ते इत्युक्ते सत्यम् अस्माभिर्न ज्ञायन्ते। एतदर्थमेव कल्पसूत्रकारैः सर्वत्र श्रुतानि अङ्गानि ऋषिभिरेव सा कृतं कल्पसूत्राणि तदर्थमेव विरचितानि अस्माभिः न ज्ञायन्ते इति कृत्वैव वयं मन्दसामर्थ्याः इति ज्ञात्वैव ऋषिभिः इदं कार्यं कृतमस्ति। अन्यत्र श्रुतं योजयित्वा कल्पसूत्राणि कृतानि तद्वत् उपासनासूत्राण्यपि कृतानि वा इति न ज्ञायते इदानीं न दृश्यन्ते कृतानि इति ऊहनीयम्। अत एव इदानीं तत् अनुष्ठाने क्लेशः तद्वत् अवश्यं कृतानि सन्ति तैः तेषाम् उपासनाविधायकाः स्मार्ताः ग्रन्थाः भवन्ति। स्मार्ताः इत्युक्ते स्मृतिरूपाः ऋषिभिः प्रणीताः ग्रन्थाः भवन्ति। इदानीमेव उक्तं खलु समाचारः इति इदानीम् उपलभ्यन्ते वा न वा इति अन्यो विषयः परन्तु तैः गुणोपसंहारं कृत्वा तत् निर्णयं कृत्वा सर्वशाखादर्शिभिः तदा सम्पादितमस्ति। तदा अस्माभिर्न ज्ञायते चेदपि तथाविधाः ग्रन्थाः भवन्ति ततः अवगन्तुं शक्यन्ते। तस्मात् विद्यैक्ये निर्णीते गुणानाम् उपसंहारं कर्तव्य एव इति प्राप्तं न इति फलम् इदं फलं सम्भवति एवञ्च फलमेव सम्भवति वा न वा इति विचाराय अधिकरणम् आरब्धम् इति अवगन्तव्यम्। अस्तु तन्नो प्रश्नं